श्रीकण्ठ तनय श्रीश श्रीकर श्रीदलार्चित श्रीविनायक सर्वेश श्रियं वासय मे कुले। गजानन गणाधीश द्विजराज विभूषित भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते। णषाष्ठवाचनाशाय रोगाट विकुठारिणे घृणापालितलोकाय वनानां पतये नमः। धियं प्रयच्छते तुभ्यं ईप्सितार्थ प्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः। पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं पशूनां पतये नमः। तटित्कोटिप्रतीकाश तनवे विश्वसाक्षिणे तपस्वी ध्यायिने तुभ्यं सेनानीभ्यश्च वो नमः। ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मतां नैकरूपाय महते मुष्णतां पतये नमः। नगजावरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यं सुमृळिकाय मीढुषे। महापातकसंघात तमहारण भयापह त्वदीय कृपया देव सर्वानव यजामहे। नवार्णरत्ननिगम्पाद सम्पुटीतां स्तुतिं भक्त्या पठन्ति ये तेषां तुष्टो भव गणाधिप। श्रीकण्ठ तनय श्रीश श्रीकर श्रीदलार्चित श्रीविनायक सर्वेश श्रियं वासय मे कुले। गजानन गणाधीश द्विजराज विभूषित भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते। णषाष्ठवाचनाशाय रोगाट विकुठारिणे घृणापालितलोकाय वनानां पतये नमः। धियं प्रयच्छते तुभ्यं ईप्सितार्थ प्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः। पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं पशूनां पतये नमः। तटित्कोटिप्रतीकाश तनवे विश्वसाक्षिणे तपस्वी ध्यायिने तुभ्यं सेनानीभ्यश्च वो नमः। ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मतां नैकरूपाय महते मुष्णतां पतये नमः। नगजावरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यं सुमृळिकाय मीढुषे। महापातकसंघात तमहारणभयापह त्वदीयकृपया देव सर्वानव यजामहे। नवार्णरत्ननिगम्पाद सम्पुटीतां स्तुतिं भक्त्या पठन्ति ये तेषां तुष्टो भव गणाधिप। इति श्रीमहागणपति नवार्णवेदपादस्तव समाप्तः। श्रीकण्ठतनय श्रीश श्रीकर श्रीदलार्चित श्रीविनायक सर्वेश श्रियं वासय मे कुले। गजानन गणाधीश द्विजराज विभूषित भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते। णषाष्ठवाचनाशाय रोगाटविकुठारिणे घृणापालितलोकाय वनानां पतये नमः। धियं प्रयच्छते तुभ्यं ईप्सितार्थ प्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः। पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं पशूनां पतये नमः। तटित्कोटिप्रतीकाश तनवे विश्वसाक्षिणे तपस्वी ध्यायिने तुभ्यं सेनानीभ्यश्च वो नमः। ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मतां नैकरूपाय महते मुष्णतां पतये नमः। नगजावरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यं सुमृळिकाय मीढुषे। महापातकसंघात तमहारण भयापह त्वदीय कृपया देव सर्वानव यजामहे। नवार्णरत्ननिगम्पाद सम्पुटीतां स्तुतिं भक्त्या पठन्ति ये तेषां तुष्टो भव गणाधिप। श्रीकण्ठतनय श्रीश श्रीकर श्रीदलार्चित श्रीविनायक सर्वेश श्रियं वासय मे कुले। गजानन गणाधीश द्विजराज विभूषित भजे त्वां सच्चिदानन्द ब्रह्मणां ब्रह्मणास्पते। णषाष्ठवाचनाशाय रोगाटविकुठारिणे घृणापालितलोकाय वनानां पतये नमः। धियं प्रयच्छते तुभ्यं ईप्सितार्थ प्रदायिने दीप्तभूषणभूषाय दिशां च पतये नमः। पञ्चब्रह्मस्वरूपाय पञ्चपातकहारिणे पञ्चतत्त्वात्मने तुभ्यं पशूनां पतये नमः। तटित्कोटिप्रतीकाश तनवे विश्वसाक्षिणे तपस्वी ध्यायिने तुभ्यं सेनानीभ्यश्च वो नमः। ये भजन्त्यक्षरं त्वां ते प्राप्नुवन्त्यक्षरात्मतां नैकरूपाय महते मुष्णतां पतये नमः। नगजावरपुत्राय सुरराजार्चिताय च सुगुणाय नमस्तुभ्यं सुमृळिकाय मीढुषे।